अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। वीर बाल दिवसः अद्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या प्रधानमन्त्री राष्ट्रीय बाल पुरस्कारं प्रदद्यादद्य। भारतस्य बालवीराणां पराक्रमं हौतात्म्यम् अनुकरणीय मूल्यानि च संस्मरति अद्य सकलः देशः। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्यां वीर बाल दिवसमुपलक्ष्य आयोज्यमाने राष्ट्रीय कार्यक्रमे गृह्णीयात् भागम्। गुरुगोविन्दसिंहस्य सुपुत्रयोः हौतात्म्यं सश्रद्धं सनमनं च स्मर्यमाणमस्ति राष्ट्रम्। गृहमन्त्री अमित शाहः अद्य नवदिल्ल्याम् आतंकवाद रोधि सम्मेलन विशेषस्य कुर्यात् उद्घाटनम्। दिवसद्वयीय सम्मेलनं राष्ट्रीय सुरक्षा प्रभावकान् विषयान् अथ आतंकवाद जनित क्षतिकारकान् विषयान् च आश्रित्य भवेदद्य विचार विहितं मन्थनम्। बांग्लादेशे नवरुद्धः जायते सनातन धर्मानुयायिनां विरुद्धं हिंसक प्रकरणक्रमः। मोहम्मद यूनुस इत्येतमालक्ष्य भृशं रोषं प्रकटितवती शेख हसीना इत्यसौ। तया उक्तं बांग्लादेशे नरकसदृशं हि वातावरणम्। अल्पसंख्याकान् आलक्ष्य जायमानं तत्र अनारतं हि शोषणम्। अथ क्रिकेट क्रीडायाः महिलावर्गे भारत श्रीलंका देशयोः मध्ये अद्य तिरुवनन्तपुरं नगरे जायेत तृतीया 20-20 स्पर्धा। पंचस्पर्धा समन्वितायां श्रृंखलायां स्पर्धाद्वयं विजित्य अग्रेसरं भारतीयं दलम् अद्यतनीं स्पर्धां सहैव श्रृंखलामपि जेतुं सज्जम्। साम्प्रतं वार्ताः विस्तृतीकृताः। अशेषे अपि देशे अद्य वीर बाल दिवसः आचर्यमाणः। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य विभिन्नक्षेत्रेषु असाधारणोपलब्ध्यर्जकेभ्यः बालेभ्यः प्रधानमन्त्री राष्ट्रीय बाल पुरस्कारान् प्रदद्यात्। ध्यातव्यमस्ति यत् प्रधानमन्त्री राष्ट्रीय बाल पुरस्कारः भारत प्रशासनेन प्रतिवर्षं वीरबालेभ्यः प्रदीयमानः प्रतिष्ठित राष्ट्रीय सम्मान ख्यापकः प्रोच्यते। पुरस्कारः एषः वीरता, कला, संस्कृति, पर्यावरण, सामाजिक सेवा, विज्ञान, प्रविधि, खेल क्षेत्रेषु असाधारणोत्कृष्टता प्रदर्शनाय प्रदीयेत। एतस्मिन् वर्षे 18 संख्याकेभ्यः राज्यकेन्द्रशासितप्रदेशेभ्यः एतस्मै सम्माननाय 20 बालानां चयनं जातमस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र वीर बाल दिवसावसरे आयोजिते राष्ट्रीय कार्यक्रमे भागं गृह्णीयात्। सम्बद्धे कार्यक्रमे च सम्बोधनमपि असौ विदध्यात्। कार्यक्रमावधौ प्रधानमंत्री राष्ट्रीय बाल पुरस्कार विजेतारः विशिष्य उपस्थिताः भवेयुः। वीर बाल दिवसावसरे केन्द्र प्रशासनं निखिले अपि देशे अनेक कार्यक्रमान् आयोजयेत्। वस्तुतः श्री गुरुगोविन्दसिंहस्य सुपुत्रयोः जोरावर फतेह सिंहयोः असाधारण साहसस्य सर्वोच्च हौतात्म्यस्य च विषये विशिष्य जनजागरणमात्रमेव उद्देश्यभूतम् अस्ति। प्रधानमंत्री नरेंद्र मोदी ह्यः लखनऊ नगरे राष्ट्र प्रेरणा स्थलस्य उद्घाटनं विहितवान्। असौ डॉक्टर श्यामा प्रसाद मुखर्जी, पंडित दीनदयालोपाध्याय, भारत रत्न अटल बिहारी वाजपेयी वर्याणां प्रतिमाः आलक्ष्य सादरं पुष्पाञ्जलिम् अर्पितवान्। तत्र एतेषां त्रयाणां महनीयपुरुषाणां 65 फीट् मिताः उच्चकास्य प्रतिमाः स्थापिताः जाताः। एकैकस्याः हि प्रतिमायाः भारः प्रायः 240 टन् मितः इति प्रोच्यते। ज्ञातव्यमस्ति यत् राष्ट्रप्रेरणास्थलस्य लोकार्पणम् अटल बिहारी वाजपेयी वर्यस्य एकाधिकैकशततम जन्मजयन्त्याः अवसरे जातम्। गोमती नद्याः तटे प्रायः 63 कोटि रूप्यकाणां व्ययेन निर्मितः परिसरः एषः 65 प्रहलमिते क्षेत्रे विस्तृतः, यस्मिन् स्वतन्त्रभारतस्य निर्माणे सर्वस्वार्पकाणां स्वतन्त्रभारतस्य महनीयपुरुषाणां जीवनम्, आदर्शाः स्थायीरिक्थजातानि च संयोजितानि संरक्षितानि च सन्ति। प्रधानमंत्री राष्ट्रप्रेरणास्थले कमलाकारे निर्मितस्य अत्याधुनिकस्य संग्रहालयस्य अपि अवलोकनं विहितवान्। असौ भारतमातुः प्रतिमाम् उद्दिश्य अपि
पुष्पाञ्जलिम् अर्पितवान्। प्रधानमन्त्री उक्तवान् यत् डॉक्टर श्यामाप्रसाद मुखर्जी भवतु वा दीनदयालोपाध्यायः उत वा अटल बिहारी वाजपेयी वर्यः एते एवंविधा महापुरुषाः आसन् ये राष्ट्राय तस्य निर्माणाय च स्वजीवनं यापितवन्तः। एतेषां महापुरुषाणां विशालप्रतिमाभिः संयुतं प्रेरणास्थलं विकसितभारतस्य सङ्कल्पं नूनं साधयेत् इति। प्रधानमंत्री नरेंद्र मोदी ह्यः भारतरत्नोपाधिभूषितं पूर्वप्रधानमन्त्रिणम् अटल बिहारी वाजपेयी वर्यं तस्याः एकाधिकशततम्याः जन्मजयन्त्याः अवसरे सश्रद्धं स्मरन् एक्स इत्याख्ये सामाजिकान्तर्जालफलके विशिष्टं सुभाषितं विभाजितवान्। सुभाषितसंविभाजनक्रमे तेन लिखितं यत् तस्य आचरणं शालीनता वैचारिकस्थैर्यं राष्ट्रहितं सर्वतः अग्रे इत्येवं भूतः सङ्कल्पः च भारतीयराजनीतिपरिदृश्ये आदर्शमानकत्वं भजन्ते। तेन स्वजीवनेन एतत् साधितं यत् श्रेष्ठता न पदेन प्रत्युत आचरणेन स्थापिता भवति। एतया एव च समाजः नवदिशाम् अवाप्नोति। ध्यातव्यमस्ति यत् डीडी न्यूज़ इत्यतः सोमवासरतः शुक्रवासरं यावत् प्रायः 7 वादने प्रसार्यमाणात् सुप्रभातम् इत्याख्यकार्यक्रमात् सुभाषितक्रमं प्रायः सप्ताहत्रयावधेः सततं प्रधानमन्त्री संविभाजयन् अस्ति इति। प्रधानमंत्री नरेंद्र मोदी ऐषमः सांसद खेल महोत्सवस्य समापन समारोहे सम्मिलितः जातः। प्रधानमंत्री एतं समारोहम् आभासीयमाध्यमेन सम्बोधितवान्। कार्यक्रमे सांसद खेल महोत्सवस्य प्रतिभागित्वेन अशेषदेशस्य युवक्रीडकाः सम्मिलिताः आसन्। प्रधानमंत्री कैश्चित् क्रीडकैः सह संवादमपि साधितवान्। क्रीडकाः सांसद खेल महोत्सवोपक्रमस्य प्रशंसां कृत्वा तत्सम्बद्धान् स्वानुभवान् अपि संविभाजितवन्तः। अत्र स्वसम्बोधनक्रमे प्रधानमंत्री निरूपितवान् यत् क्रीडानां वर्धनाय नैरन्तर्येण प्रयासाः विधीयमानाः इति। असौ प्रोक्तवान् यत् सांसद खेल महोत्सवः जनान्दोलनत्वेन परिवर्तमानः इति। देश भर में 290 से अधिक सांसदों की इस कार्यक्रम का योजना करना, लाखों नौजवानों को जोड़ना और 1 करोड़ से ज्यादा युवा खिलाड़ियों द्वारा इसमें रजिस्ट्री करवाना देश के हर कोने की हिस्सेदारी है और शहरों से लेकर गांव तक हर पृष्ठभूमि के युवाओं की सहभागिता ये दिखाता है कि इसका स्केल कितना बड़ा है। अद्य नवदिल्ल्यां गृहमन्त्री अमित शाहः आतङ्कवादरोधि सम्मेलनस्य उद्घाटनं कुर्यात्। एतद्धि आतङ्कवादरोधि सम्मेलनं दिवसद्वयं यावत् आयोज्येत। एतस्मिन् सम्मेलने राष्ट्रियसुरक्षाप्रभावकान् विषयान् अथ आतङ्कवादजनितक्षतिकारकविषयान् च आश्रित्य विचारविहितं मन्थनं भवेत्। नवी मुम्बईस्थे अन्ताराष्ट्रिय विमानपत्तने प्राथम्येन वाणिज्यिकोड्डयनस्य सञ्चालनम् आरब्धम् अभवत्। अत्र प्रथमं विमानम् इण्डिगो समवायस्य बेङ्गलूरु विमानपत्तनतः समागतम्। प्रथमस्य एतस्य वाणिज्यिकोड्डयनस्य अथ ह्यस्तन क्रिस्मस् पर्वणः च हर्षक्रमे समेषां यात्रिकाणां विमानपत्तने उपायनसमर्पणेन सह भव्यं स्वागतं जातम्। ध्यातव्यमस्ति यत् एतस्य अन्ताराष्ट्रिय विमानपत्तनस्य उद्घाटनं प्रधानमन्त्रिणा नरेन्द्रमोदिना गतस्य अक्टोबर् मासस्य 8 दिनाङ्के विहितमासीत्। साम्प्रतमत्र प्रातः 8 वादनात् रात्रेः 8 वादनं यावदेव उड्डयनगतं परिचालनं सम्पाद्यमानं जायते। तावत् अग्रिमवर्षस्य फेब्रुवरी मासात् समग्रं सञ्चालनमत्रत्यं चरणबद्धरीत्या 24 होरावध्यर्थं जायेत। नवी मुम्बईस्थस्य विमानपत्तनस्य विकासकार्यं 5 चरणेषु जायमानम् इत्यपि अवधातव्यतथ्यम्। वाराणसीस्थेन IUCT इत्येतेन प्रशिक्षणपरिणसंस्थानेन आङ्किकीयशिक्षणविधिजातम् अथ संस्कृतिसहकृतम् अध्ययनं च समाश्रित्य 7 दिवसीयः कार्यक्रमः आयोज्यमानः अस्ति। वस्तुतः भारतप्रशासनस्य विदेशमन्त्रालयान्तर्गत वैश्विकदक्षिणसहयोगपक्षतः भारतीयप्राविधिकार्थिकसहकारिताकार्यक्रमः विशिष्टः एषः आयोज्यमानः अस्ति। अत्र श्रीलङ्का, बेलारूस्, कम्बोडिया इत्यादिभ्यः 24 देशेभ्यः 40 संख्याकाः शिक्षकाः भागं गृह्णन्तः सन्ति।
उत्तराखण्डराज्ये श्रीमद्भगवद्गीतायाः अध्ययनम् अनिवार्यं विहितमस्ति। एतस्य हि कार्यान्वयनं तावत् अधुना अवलोक्यमानमपि। अवलोकयन्तु एतद्विषयकं संक्षिप्तवृत्तं भवन्तः। बांग्लादेशे न अवरुद्धः जायते सनातनधर्मानुयायिनां विरुद्धं हिंसकप्रकरणक्रमः। तत्र मोहम्मद यूनुस् इत्येतमालक्ष्य भृशं रोषमपि शेख हसीना इत्यसौ प्रकटितवती। तावत् तया उक्तं यत् बांग्लादेशे नरकसदृशं हि वातावरणं जातमस्ति। तत्र अल्पसङ्ख्याकान् आलक्ष्य अपि अनारतं हि शोषणमपि जायमानम्। थाईलैंड कंबोडिया देशयोः सीम्नि सनातनपरम्पराश्रितस्य भगवतः विष्णोः मूर्तेः विपातनखण्डनप्रकरणम् उद्दिश्य विदेशमन्त्रालयेन सद्यः एव आधिकारिकवक्तव्यं प्रख्यापितं। विदेशमन्त्रालयेन उक्तं यत् अस्माभिः सद्यः एव स्थापितायाः सनातनपरम्पराश्रितस्य देवस्य मूर्तेः ध्वंसनख्यापकं प्रतिवेदनं दृष्टम्। एषा हि मूर्तिः थाईलैंड कंबोडिया सीमवर्ति विवादयुतप्रभाविते क्षेत्रे अस्ति स्थिता। सनातनबौद्धदेवेभ्यः सम्पूर्णक्षेत्रस्य एतस्य जनाः अपि अस्माकं रिक्तस्य भागरूपेण बहुसम्माननं प्रयच्छन्ति, तेषां च पूजनमपि कुर्वन्ति। तावत् क्षेत्रीयाभ्यर्थनायाः पश्चादपि एतादृशम् अनर्गलकार्यम् अशेषविश्वस्य सनातनानुयायिनां भावान् आहतान् करोति। एवं कथमपि न भवेत्। वयं पुनः पक्षद्वयाय ससंवादं कूटनीतिनयं स्वीकर्तुं, पुनः शान्तिं स्थापयितुम्, इतोपि जीवनस्य सम्पत्तेः च हानिं कथमपि न विधातुं च अध्यर्थनां कुर्मः इति। क्रिकेट क्रीडायाः महिलावर्गे भारत-श्रीलङ्का देशयोः मध्ये अद्य तिरुवनन्तपुरं नगरे तृतीया 20-20 स्पर्धा जायेत। ध्यातव्यमस्ति यत् पञ्चस्पर्धासमन्वितायां शृङ्खलायां स्पर्धाद्वयं विजित्य अग्रेसरं भारतीयं दलम् अद्यतनीं स्पर्धां सहैव एतां शृङ्खलामपि जेतुं सर्वथा सज्जमस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।